दत्तम बन दोपदा देवता दत्तम वर्ग महोत्सव वार्षिकोत्सव्यां पूजा कृत्य संकल्प्यां अस्य जमानस्यां गोत्रोद्भवस्यां इस्राएल गोत्रोद्भवस्यां अस्य जमानस्यां दस्यां दत्तमानं दस्यां सर्वकुटुम्बानां क्षेमस्थैर्यदैर्य विजयी मनोवाञ्छा परिसिद्धिरस्तु अस्य जमानस्य गोत्रोद्भवस्यां गणराय गोत्रोद्भवस्यां समय गौडानां दस्यां सकलकुटुम्बानां अस्य यजमानस्य गोत्रोद्भवस्यां मल्लिके गोत्रोद्भवस्यां अस्य यजमानस्य दस्यां कान्तम्मानां दस्यां शान्तम्मानां दस्यां सकलकुटुम्बानां अस्य यजमानस्य गोत्रोद्भवस्यां साधुराय गोत्रोद्भवस्यां अस्य यजमानस्य दस्यां मुनिम्मानां दस्यां सकलकुटुम्बस्यां अस्यां शुभदितो अस्य यजमानस्य गोत्रोद्भवस्यां कण्डराय गोत्रोद्भवस्यां अस्य यजमानस्य दस्यां श्रीनिवास नाम दस्यां शुभदितो अस्य यजमानस्य गोत्रोद्भवस्यां राधा गोत्रोद्भवस्यां मोहन सम्मानां दस्यां सुनन्दम्मानां न्यः मणि बाबूनां दस्यां प्रसाद नाम दस्यां सकलकुटुम्बस्यां शुभदितो अस्य रेड्डप्पानां न्यः ममतानां दस्यां शांशुकानां दस्यां सकलकुटुम्ब वज्राजप्पानां दस्यां श्रीलम्मानां न्यः सदनगौडानां दस्यां अभिवृद्ध्यर्थम् उत्तरीयोत्तरे अभिवृद्ध्यर्थम् इष्टकामे प्रसिद्ध्यर्थम् द्रौपदा देवी कृपा कटाक्षाम् अनुग्रह प्रसादित्यर्थम् गंगाबाई देवता कृपा कटाक्षाम् अनुग्रह प्रसाद सिद्धिरस्तु इति संकल्प्य अधोनदासे वदोद्योतानिति एकता ब्रह्मरूपदे एकतैव यजमान आयुष्तेजो ददाति सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थे शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते पूर्णं परिराजनं समर्पयामि विराजनं गोविन्दो गोविन्दो सुवर्णारतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवे जातवे ध्रुवन्ते राजावरुणो ध्रुवन्ते बृहस्पतिः ध्रुवन्त इन्द्रस्यादृश्यां राष्ट्रं धारयतां ध्रुवं ध्रुवं ध्रुवन्ते राजावरुणो ध्रुवन्ते बृहस्पतिः ध्रुवन्त इन्द्रस्यादृश्यां राष्ट्रं धारयतां ध्रुवं ध्रुवं ध्रुवन्ते राजावरुणो ध्रुवन्त इन्द्रस्यादृश्यां राष्ट्रं धारयतां ಬೇಡ ಬೇಡ ಯಾರಿಗೂ ಬೇಡ ಮೂಡಲಕಿರಣ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ ಅನ್ನು ತಪ್ಪದೇ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಲೈಕ್ ಮಾಡಿ, ಶೇರ್ ಮಾಡಿ. ನಮ್ಮ ಮುಂಬರುವ ಎಲ್ಲಾ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಪಕ್ಕದಲ್ಲೇ ಇರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ.